भगवद्गीता अस्माकं कृते एका मार्गदर्शिका एव। 5,000 वर्षात् पूर्वं भगवान् श्रीकृष्णः अर्जुनस्य कृते यम् उपदेशं दत्तवान्, सः न केवलम् अर्जुनस्य कृते किन्तु सम्पूर्णविश्वस्य कृते एव आसीत्। इति कारणेन एव वयं यदा गीतां पठामः तदानीं निश्चयेन वयमपि अस्माकं प्रश्नानाम् उत्तराणि तत्र प्राप्तुं शक्नुमः। किन्तु तत्र अपि कतिचन श्लोकाः एतादृशाः भवन्ति यद् अस्माकं जीवने बहु उपकाराय भवति। तान् पठित्वा वयम् अनेकविध उत्तराणि प्राप्तुं शक्नुमः। कतिचन अध्यायान् कण्ठस्थीकुर्मः, किन्तु तत्र अपि एकः श्लोकः एतादृशः भवति, बहु सामीप्यं भवति तेन श्लोकेन सह। सः एव श्लोकः यदि सर्वदा अस्माकं पुरतः भवति तर्हि अस्माकं लक्ष्यं प्रति बहु सरलतया गच्छामः किल। तदर्थमेव अद्य भगवद्गीतायाः मम प्रियश्लोकम् अहं लिखित्वा सर्वदा मम पुरतः स्थापयितुं निश्चयं कृतवती अस्मि। इदानीन्तनयुगे वयं बहुवारं सामाजिकमाध्यमेषु भिन्नभिन्न कोट्स् इत्युक्ते सुवचनानि पठामः। तदपेक्षया अस्माकं प्राचीन श्रीमद्भगवद्गीतां पठित्वा ततः अस्माकं प्रियम् एकं श्लोकम् अस्माकं पुरतः स्थापयामः चेत् मम प्रियश्लोकः एषः। भवतां प्रियश्लोकः कः? कामेण्ट् कुर्वन्तु।